माणिक्यवीणामुपलाळयन्तीं मदालसां मञ्जुलवाग्विलासां माहेन्द्रनीलद्वितिकोमलाङ्गीं मातङ्गकन्यां मनसा स्मरामि चतुर्भुजे चन्द्रकलावतंसे कुचोन्नते कुङ्कुमरागशोणे पुण्ड्रेक्षुपाशाङ्कुशपुष्पबाणहस्ते नमस्ते जगदे माता मरदकश्यामा मातङ्गी मदशालिनी कुर्यात्कटाक्षं कल्याणि कदम्बवनवासिनी जय मातङ्गतनये जय नीलोल्पलद्युदे जय सङ्गीतरसिके जय लीलाशुकप्रिये जय जननी सुधा समुद्रान्धरुद्यन्मणिद्वीपसंरूढभिल्वाढवी कल्पद्रुमाकल्पकादम्बकान्दारवासप्रिये कृत्तिवासप्रिये सर्वलोकप्रिये सादरारब्धसङ्गीतसम्भावना सम्भ्रमालोलनीपस्रगा बद्धचूलीसनाधत्रिके सानुमत्पुत्रिके शेखरीभूतशीदांशुरेखामयूखावलिबद्धसुस्निग्धनीलालकश्रीणिशृङ्गारिते लोकसम्भाविते कामलीलाधनुस्सन्निभ्रूलता पुष्पसन्दोहसन्देहकृल्लोचने वाक्सुधासे चने, चने। चारुगोरोचना पङ्केळीललामाभिरामे सुरामे रमे प्रोल्लसद्वालिका मौक्तिकश्रेणिकाचन्द्रिका मण्डलोद्भासि लावण्य गण्ढस्थलन्यस्तकस्तूरिकापत्ररेखासमुद्भूतसौरभ्य सम्भ्रान्त भृङ्गाङ्गनागीत सान्द्रीभवन्मन्द्रतन्द्रीस्वरे सुस्वरे भास्वरे वल्लकीवादनप्रक्रियालोलताळीदलाबद्धताटङ्गभूषाविशेषान्विते सिद्धसम्मानिते नीलोल्पले श्यामले पूरिदाशेषलोगाभिवाञ्छाभे निर्मले श्रीभले स्वेदबिन्दुलसल्भाललावण्यनिष्यन्दसन्दोहसन्देह सर्वमन्त्रात्मिके कालिके मुग्धमन्दस्मिदोदारभक्त्रस्फुरत्पूकताम्बूलखण्डोत्करे ज्ञानमुद्राकरे सर्वसम्वत्करे पद्मभासत्करे श्रीकरे कुन्दपुष्पद्युतिस्निग्धदन्दावली निर्मलालोलकल्लोलसम्मेलन स्मेरशोणाधरे चारुवीणाधरे पक्वबिम्बाधरे सुललितनवयौवनारम्भचन्द्रोदयोद्येललावण्यदुग्धान्नवाविर्भवत् कम्बुबिम्बोगभृत्कन्धरे सत्कलामन्दिरे मन्धरे दिव्यरत्नप्रभाबेन्दुरच्छन्नहारादिभूषा समुद्योदमानानवद्याङ्कशोभे शुभे रत्नकेयूररश्मिच्छडापल्लवप्रोल्लसद्दोल्लताराजिते योगिभिः पूजिते विश्वदिङ्मण्डलव्यापि माणिक्यते जस्फुरत्कङ्कणालं कृते विभ्रमालं कृते साधुभिः सत्कृते वासरारम्भवेलासमुजृम्भमाणारविन्दप्रदिद्युन्दिपाणिद्वये सन्ददोद्यन्दये अद्वये दिव्यरत्नोर्मिकादिधिस्तोमसन्ध्यायमानां कुली प्रभामण्डले सन्नदाखण्डले चित्प्रभामण्डले प्रोल्लसत्कुण्डले तारकाजालनीकाशहारावलिस्मेरचारुस्तना भोगभारानमन्मध्यवल्ली बलिच्छेदबीजिसमुल्लाससन्दर्शिदाकारसौन्दर्यरत्नाकरे वल्लगीभृत्करे किङ्करश्रीकरे हेमकुम्भोमोत्तुङ्गवक्षोजभारावनं रे त्रिलोकावनं लसद्वृत्तगम्भीरनाभीसरस्थीरशैवालशङ्काकरश्याम रोमावलीभूषणे मञ्जुसम्भाषणे चारुषिञ्जत्कटिसूत्रनिर्भर्सितानं गलीलाधनुशिञ्जिनीडम्बरे दिव्यरत्नाम्बरे पद्मरागोल्लसन्मेघलाभासुरश्रोणि स्वर्णभूभृत्तले चन्द्रिकाशीतले विकसितनवकिंशु कादाम्ब्रदिव्यांशु गच्छन्न चारुरुशोभापराभूतसिन्दूरशोणायमानेन्द्रमादं ग हस्तार्गले वैभवानर्गले श्यामळे कोमलस्निग्धनीलोल्पलोल्पादितानंग गतो नीरशङ्गागरोदार चारुलीलागते नम्रदिक्पालसीमन्दिनीकुन्दलस्निग्धनीलप्रभापुञ्जसञ्जात दुर्वाङ्गुराशङ्गसारङ्गसंयोगरिं खन्नखेन्दुज्वले प्रोज्ज्वले निर्मले प्रह्वदेवेश लक्ष्मीश भूतेश तोयेश वाणीश कीनाश दैत्येश यक्षेश वायुग्निकोटीरमाणिक्यसंघृष्टबालातबोद्धाम लाचारसारुण्यतारुण्यलक्ष्मी गृहीदां घ्रिपद्मे सुपद्मे उमे सुरुचिरनवरत्नपीठस्थिते सुस्थिते रत्नपद्मासने रत्नसिंहासने शङ्घपद्मद्वयोपाश्रिते विश्रुते तत्र विघ्नेशदुर्गावडुक्षेत्रपालयुते मत्तमादङ्गकन्यासमूहान्विते भैरवैरष्टिभिर्वेष्टिदे मञ्जुलामेन गाद्यं गनामानिते दे। देवि वामादिभिः शक्तिभिः सेविदे धातृलक्ष्म्यादिशक्त्यष्टकैस्संयुते मातृकामण्डलैर्मण्डिते यक्षगन्धर्वसिद्धां गनामण्डलैरर्चिते भैरवीसंवृते पञ्चबाणात्मिके पञ्चबाणेन रत्याज प्रीतिभाजा वसन्तेन चानन्दिते भक्तिभाजां परं श्रेयसे कल्पसे योगिनां मानसे द्योतसे छन्दसामोजसे भ्राजसे गीतविद्याविनोदादितृक्ष्णेन कृष्णेन सम्पूज्यसे भक्तिमच्चेदसा वेधसा स्तूयसे विश्वहृद्येन वाद्येन विद्याधरैर्गीयसे श्रवणहरणदक्षिणकोणया वीणया किन्नरैर्गीयसे यक्षगन्धर्वसिद्धाङ्गनामण्डलैरर्चसे सर्वसौभाग्यवाञ्चावधिभिर्वधूभिस्सुराणां समाराध्यसे सर्वविद्याविशेषात्मकं चाडुगाधासमुच्चारणम् कण्ठमुल्लोलसत्वर्णराजित्रयं कोमलश्यामलोदारपक्षद्वयं तुण्डशोभादिदूरीभवत् किं शुकं तं शुकं लालयन्ती परिक्रीडसे पाणिपद्मध्ययेन क्षमालामभि स्पाटिकीं ज्ञानसारात्मकं पुस्तकम् चापरेणाङ्कुशम्पाशमाभिभ्रति येन सञ्जिन्ध्यसे चेदसा तस्य वक्त्रान्तराद्गद्यपद्यात्मिका भारदीनिस्सरेत् येन वा भागृदिर्भाव्यसे तस्य वश्या भवन्ति स्त्रियः पूरुषा येन वा शादकुम्भद्युदिर्भाव्यसे सोऽभि लक्ष्मीसहस्रैः परिक्रीडते किं न सिद्धेत् बभुश्यामलं कोमलं चन्द्रचूडान्निदं तावगं ध्यायत तस्य लीला लीलासरोवारिधि तस्य केलीवनं नन्दनं तस्य भद्रासनं भूतलं तस्य गीर्देवता किङ्गरी तस्य चाज्ञाकरी श्री सोयं। सर्वतीर्थात्मिके सर्वमन्त्रात्मिके सर्वतन्त्रात्मिके सर्वयन्त्रात्मिके सर्वचक्रात्मिके सर्वशक्त्यात्मिके सर्वपीठात्मिके सर्वतत्त्वात्मिके सर्वविद्यात्मिके सर्वयोगात्मिके सर्वनादात्मिके सर्ववर्णात्मिके सर्वशब्दात्मिके सर्वविश्वात्मिके सर्वदीक्षात्मिके सर्वसर्वात्मिके सर्वगे सर्वरूपे जगन्मातृके पाहि मां पाहि मां पाहि मां देवि तुभ्यं नमो देवि तुभ्यं नमो देवि तुभ्यं नमा